அனைவருக்கும் எஸ்பி ஸ்லோகாஸின் இனிய வணக்கம். ஸ்ரீ வெங்கடேஸ்வர சுப்ரபாதம். ஓம் ஓம் ஓம். கௌசல்யா சுப்ரஜா ராமபூர்வா சந்தியா பிரவர்த்ததே. உத்திஷ்ட நரசார்தூல கர்த்தவ்யம் தைவமான்ஹிகம். கௌசல்யா சுப்ரஜா ராமபூர்வா சந்தியா பிரவர்த்ததே. உத்திஷ்ட நரசார்தூல கர்த்தவ்யம் தைவமான்ஹிகம். உத்திஷ்டோ உத்திஷ்ட கோவிந்த உத்திஷ்ட கருடத்வஜ உத்திஷ்ட கமலாகாந்த த்ரைலோக்யம் மங்களம் குரு. உத்திஷ்டோ உத்திஷ்ட கோவிந்த உத்திஷ்ட கருடத்வஜ உத்திஷ்ட கமலாகாந்த த்ரைலோக்யம் மங்களம் குரு. மாதः சமஸ்த ஜகதாம் மதுகைட்டபாரேः வக்ஷோ விஹாரிணி மனோகர திவ்யமூர்த்தே ஸ்ரீஸ்வாமினி ஸ்ரிதஜனப்ரியதானசீலே ஸ்ரீவேங்கடேஷ தயிதே தவ சுப்ரபாதம். மாதः சமஸ்த ஜகதாம் மதுகைட்டபாரேः வக்ஷோ விஹாரிணி மனோகர திவ்யமூர்த்தே ஸ்ரீஸ்வாமினி ஸ்ரிதஜனப்ரியதானசீலே ஸ்ரீவேங்கடேஷ தயிதே தவ சுப்ரபாதம். தவ சுப்ரபாதமரவிந்தலோச்சனே பவது பிரசன்னமுகச்சந்திரமண்டலே விதிசங்கரேந்திரவனிதாபிரர்ச்சிதே वृषशैलनाथ दयिते दयानिधे. अत्र्यादिसप्तऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः शेषादृशेखरविभो तव सुप्रभातम्. पञ्चाननाब्जभव षण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तुवन्ति भाषापतिः पठति वासरशुद्धिमारात् शेषादृशेखरविभो तव सुप्रभातम्. ईषत्प्रफुल्लसरसीरुहनारिकेलभूगद्रुमादिसुमनोहरपालिकानाम् आवाति मन्दमनिलः सह दिव्यगन्धैः शेषादृशेखरविभो तव सुप्रभातम्. ईषत्प्रफुल्लसरसीरुहनारिकेलभूगद्रुमादिसुमनोहरपालिकानाम् आवाति मन्दमनिलः सह दिव्यगन्धैः शेषादृशेखरविभो तव सुप्रभातम्. उन्मील्य नेत्रयुगमुत्तमपञ्जरस्थाः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमतकेलिशुकाः पठन्ति शेषादृशेखरविभो तव सुप्रभातम्. तन्त्रीप्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितं तव नारदोऽपि भाषासमग्रमसत्कृतचारुरम्यं शेषादृशेखरविभो तव सुप्रभातम्. भृङ्गावली च मकरन्दरसानुविद्ध झुङ्कारगीतनिनतैः सह सेवनाय निर्यात्युपान्तसरसी कमलोदरेभ्यः शेषादृशेखरविभो तव सुप्रभातम्. योषागनेन वरदत्नि विमथ्यमाने घोषालयेषु दधिमन्तनतीव्रघोषाः रोषात्कलिं विदधते ककुभश्च कुम्भाः शेषादृशेखरविभो तव सुप्रभातम्. पद्मेशमित्रशतपत्रगतालिवर्गाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्या भेरीनिनादमिव बिभ्रति तीव्रनादम् शेषादृशेखरविभो तव सुप्रभातम्. श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयार्थिनो हरविरिञ्चि सनन्दनाद्याः द्वारे वसन्ति वरनीत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचलवेङ्कटात्रिनारायणाद्रिवृषभात्रिवृषाद्रिमुख्याम् आख्यां त्वदीयवसतेरनिशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवापरा शिवसुरेशकृशानुधर्म रक्षोऽम्बुनाथ पवमानधनाधिनाथाः बद्धाञ्जलि प्रविलसन्निजशीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। धाटीषु ते विहगराज मृगाधिराज नागाधिराज गजराज हयाधिराजाः स्वस्वाधिकारमहिमाधिकमर्तयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमबुधवाक्पतिकाव्यशौरि स्वर्भानुकेतुदिविशत्परिषत्प्रधानाः त्वद्दासदासचरमावधिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। तत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजान्तरङ्गाः कल्पागमाकलनया कुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमां श्रयन्तः मर्त्या मनुष्यभुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायकदयादिगुणामृताब्धे देवादिदेव जगदेकशरण्यमूर्ते श्रीमन्ननन्तगरुडादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तमवासुदेव वैकुण्ठमाधव जनार्दन चक्रपाणे श्रीवत्ससिंह शरणागतपारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्धर्भदर्भहरसुन्दरदिव्यमूर्ते कान्ताकुचाम्बुरुहकुट्मललोलदृष्टे कल्याणनिर्मलगुणाकरदिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमटकोलनृसिंहवर्णिन् स्वामिन् परश्वततपोधनरामचन्द्र शेषां शराम यदुनन्दन कल्किरूप श्रीवेङ्कटाचलपते तव सुप्रभातम्। येलालवङ्गघनसारसुगन्धितीर्थं दिव्यं वियत्सरितुहेमघटेषु पूर्णं धृत्वाद्यवैदिकशिखामनयप्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुदेति विकचानि सरोरुहानि। सम्पूरयन्ति निनधैककुभो विहङ्गाः श्रीवैष्णवा सततमर्तितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादया सुरवराः समहर्षयस्ते सन्तः सनन्दनमुखास्तव योगिवर्याः धामान्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवासनिरवद्यगुणैकसिन्धो संसारसागरसमुत्तरनैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवासनिरवद्यगुणैकसिन्धो संसारसागरसमुत्तरनैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थं वृषाचलपतेरिह सुप्रभातं ये मानवा प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परात्तसुलभां परमां प्रसूते। इत्थं वृषाचलपतेरिह सुप्रभातं ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते। इति श्री वेङ्कटेश சுப்ரபாதம் சம்பூர்ணம். இது போன்ற ஸ்லோகங்களுக்கும் ஆன்மீக விஷயங்களுக்கும் நம்ம சேனலை சப்ஸ்கிரைப் பண்ண மறந்துடாதீங்க. நல்லதே நடக்கட்டும், நன்மையே பிறக்கட்டும். நன்றி, வணக்கம்.